गोसावित्रिस्तोत्र नारायणं नमस्कृत्य देवीं त्रिभुवनेश्वरी गोसावित्रीं प्रवक्ष्यामि व्यासेनोक्ता सनातनी यस यस्य श्रवणमात्रेण सर्वपापैः प्रमुक्षसे गवां विश्वसितम् वेदाः षडङ्गपदक्रमाः शिक्षाव्याकरणं छन्दो निरुक्तज्योतिषं तथा एत इन्द्रविष्णो स्वयं स्थितौ शिरो ब्रह्म गुरुस्कन्धे ललाटे ऋषभत्वजः कर्णयोरश्विनौ देवौ चक्षुषोः शशिभास्करौ दन्तेषु मरुतो देवाः जिह्वायां च सरस्वती कण्ठे च वरुणो देवो हृदये हव्यवाहनः उदरे पृथिवी देवी सशैव नृष्ठे पृष्ठे वैवस्वतो यमः वल्मीकतः श्रवणतो वसुधात्मनस्ते जातो बभूव स मुनिः कवि सार्वभौमः गोदे किमद्भुतमिदं यदवि स्वदन्ते वक्त्रविन्दमकरन्द निभाः प्रबन्धाः अपाने सर्वतीर्थानि गोमूत्रे जाह्नवी स्वयम् धृतिः पुष्णुर्महालक्ष्मी गोमये संस्थिताः सदा नासिका स्मारः सागराः पूर्णा गवां एव पयो हरे खुरमध्ये शुष् गद्भर्वाः खुराग्रे पन्न श्रिताः खुराणां पश्चिमे भागे ह्यप्सराणां गणाः स्मृताः पितरा ृषयोमपूपेषु चर्मण्येव प्रजापतिः च रुवेदे च प्रजापतिः एवं विष्णुमयं गात्रम् तासां गोप्ता स केशवः गवां प्रदक्षिणीकृता तेन सप्तद्वीपा वसुन्धरा कामदोघी स्वयं काम्रासस्य विशेषोऽस्ति हस्त सम्पूर्ण शतप्राणभूतेन सम नित्यं शृणुया वा समाहितः ब्राह्मणो लभते विद्यां क्षेत्रयो राज्यमश्नुते वैशोधन समृद्धः स्याश्चोद्र प्रमुच्यते गर्भिणी जनयतु पुत्रं कन्या भर्तारमाप्नुयात् सायं प्रातस्तु पठ शान्ति स्वस्य यनं महत् अहो रात्रकृतैः पापैस्तक्षणात् परिमुच्यसे तु गोसहस्रस्येत्युक्तम् ये ब्रह्मणा पुरा गावोमि व्यग्रतः सन्तु गावोमि सन्तु पृष्ठतः ृदये सन्तु गवाभ्ये वसाम्यहम् सुरभिर्मैष्टवी माता नित्यं विष्णुपदे स्थिता गोड्रा सन्तु मया दत्तं सुरभिः प्रतिगत्यताम् गावो मे मातरः सर्वाः सर्वे मे पितनोरुषा भ्रासमुष्टिं मया दत्तं सुरभिप्रतिगृह्यतां फलानां गोसहस्रस्य पदध्या ब्राह्मणोत्तमे सर्वतीर्थाधिकं पुण्यम् इत्युक्तं ब्रह्मणा पुरा मस्ते अधिकम्